श्री श्री गुरु गौरांग जयत श्री ब्रह्म संहिता ईश्वर परम कृष्ण सच्चिदानंद विग्रह अनादिरादिर गोविंद सर्वकारण कारणम चिंता मुनिपकर सर्व सुकाल प्रवीक्ष लक्षावृतेषु सुरवेरविपालयम् लक्ष्मी सहस्रशतसं ब्रह्मसेवमानं गोविन्दमादिपुरुषं समहां भजामि धेनुं क्वनन्तं अरविन्ददलाय कक्षम् बर्हावतम समुसिताम्बुदसुन्दराङ्गम् कन्दर्पकोटिकमणि विशेषशोभां गोविन्दमादिपुरुषं तमहां भजामि अद्वैतम् अच्युतम् अनादिमनन्तरूपम् आद्यं पुराणपुरुषं नवयौवनं च वेदेषु दुर्लभम् अदुर्लभम् आत्मभक्तौ गोविन्दमादिपुरुषं तमहां भजामि प्रेमाञ्जनसरितभक्तिविलाचनेन सन्तः सदैव हृदयेषु विलाकयन्ति यम श्याम सुन्दराम चिन्तगुणस्वरूपा गोविन्दमादिपुरुषं तमहां भजामि रमादिमूर्तिषु कला नियमेण तिष्ठामि नानावतारामकरादभुवनेषु किन्तु कृष्णः स्वयं समभवत् परमः पुमान्यो गोविन्दमादिपुरुषं तमहां भजामि लोकनाम्नि जदाम्नि तले सतस्य देवी महेश हरिधाम सुतेषु तेषु ते ते प्रभावनिचया विहितास्तयन गोविन्दमादिपुरुषं तमहां भजामि सृष्टि स्थिति प्रलय साधन शक्तिरेका सा एव यस्य भुवनानि विभर्ति दुर्गा इच्छानुरूपमपि याच्च च चेष्टते सा गोविन्दमादिपुरुषं तमहां भजामि क्षीरं यतदधिविकारविशेषयुगा सञ्जायति नः ततः पृथगतिरेत यः क्षमतामयीपि ततः समपैति कार्यात् गोविन्दमादिपुरुषं तमहां भजामि दीपारचिरेव हि दशन्तरम् अभ्युपेत्यो दीपायतु विप्रीत हेतु सुमान धर्मा यस्ताद्रिगेव हि च विष्णुतया विभाति गोविन्दमादिपुरुषं तमहां भजामि यात पाद पल्लव युगम् विनिधाय कुम्भ द्वन्दे प्रणाम समये सगनादिराजम् विघ्नान् विहन्त मनमस्य जगत्तयस्य गोविन्दमादिपुरुषं तमहां भजामि। निताय गौर।